देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियतः प्रणतास्मतां रुद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः जत्स्नायै चन्दुरूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणतावृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भविताङ्लक्ष्म्यै सर्वाण्यै ते नमो नमः दुर्गायै दुर्गपालायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्वै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनत्त अभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण शासिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण शासिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण शासिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण शासिता नमस्तस्यै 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 नमो नमः